ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु शैशिकप्रकरणे भवामः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र 19 पाठः अथवा 19 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे सर्वादौ अस्माभिः तत्र सूत्रं पठितम् अमावास्याया वा इति। तस्य अर्थः दृष्टः यत् अमावास्या इति शब्दात् उन् प्रत्ययः विकल्पेन भवति तत्र जातः इत्यस्मिन् अर्थे। सम्यक् रूपद्वयं तत्र अस्माभिः साधितम् अमावास्यकः इति अमावास्यः इति। तत्र एकदेशविकृतन्यायेन अमावस्य इति शब्दादपि अमावस्या इति शब्दादपि वुन् प्रत्ययः भवति। अतः अमावस्यकः अमावस्यः इति आमावस्यः इति रूपद्वयं तत्र सिद्धं भवति। ततः परम् अच इति सूत्रम् अस्माभिः पठितं। नाम अमावास्या अथवा अमावस्या इति शब्दात् अ इति प्रत्ययः अपि भवति तत्र जातः इत्यस्मिन् अर्थे। अतः अमावस्यः इति रूपं साधितम्। ततः परम् अस्माभिः सूत्रं पठितं सिन्ध्वपकराभ्यां कन् इति। तत्र सिन्धुशब्दात् अपकरशब्दाच्च तत्र जातः इत्यस्मिन् अर्थे कन् इति प्रत्ययः भवति। तत्र सिन्धुकः अपकरकः इति रूपद्वयम् अस्माभिः साधितं। तत्र सिन्धुकः इत्यत्र कच्छाद्यणि मनुष्य वुञ्च प्राप्ते कन् भवति। अपकरकः इत्यत्र औत्सर्गिके अणि प्राप्ते कन् प्रत्ययः विधीयते। तदनन्तरम् अणयुञ्च इति सूत्रम् अस्माभिः पठितं। नाम सिन्धु अपि च अपकर इत्यस्मात् शब्दात् अण अपि च ऐ इति प्रत्ययद्वयमपि भवति। प्रत्ययद्वयेन सैन्धवः आपकरः इत्येव रूपं साध्यते, परन्तु स्वरे तत्र विशेषो भवति इति अस्माभिः दृष्टम्। तदनन्तरम् अस्माभिः शविष्ठा फल्गुन्यनुराधा स्वातितिष्य पुनर्वसु हस्तविशाखा षाढा बहुला लुक् इति सूत्रं पठितम्। तत्र नाम एतेभ्यः नाम अत्र ये शब्दाः पठिताः ते अपि च नक्षत्रवाचिनः एते भवन्ति। एतेभ्यः नक्षत्रवाचिभ्यः परस्य जातार्थप्रत्ययस्य लुक् भवति। लुग् विधायकम् इदं सूत्रम् अस्माभिः पठितम्। लुकि सति तद्धितुल्लुकि इति अग्रिमेण सूत्रेण स्त्रीप्रत्ययस्य उपसर्जनस्त्रीप्रत्ययस्य लुक् व्यवस्था अपि पठिता। अतः शविष्ठासु जातः शविष्ठः फल्गुनः इत्यादीनि रूपाणि तत्र साधितानि। ततः परं तत्र वार्तिकं पठितं यत् तत्र चित्रारेवती रोहिणीभ्यः स्त्रियामुपसङ्ख्यानम् इति वार्तिकं तत्र पठितं। तत्र चित्रायां जाता चित्रा इति रूपं सिद्ध्यति। रेवत्यां जाता रेवती, रोहिण्यां जाता रोहिणी इत्येव भवति इति। तत्र विशिष्टः कश्चन सिद्धान्तः चर्चितः। तत्र उक्तं रेवती रोहिणी आभ्यां लुक् तद्धितुलुकि नाम तदेव तत्र जातः इत्यस्मिन् अर्थे यः विधीयते प्रत्ययः अत्र अणादिः तस्य लुक् भवति। लुक् तद्धितुलुक् इति लुकि कृते नाम स्त्रीप्रत्ययस्य लुकि कृते पिप्पल्यादेः आकृतिगणत्वात् पुनः ङीष् नाम गौरादिगणे अवान्तरगणः यः पिप्पल्यादिः गणः सः तत्र आकृतिगणः भवति। अतः अनयोः शब्दयोः तत्र अन्तर्भावात्
पुनः ङीष् प्रत्ययः विधीयते। रेवती इत्येव रूपं स्त्रियां लभ्यते, रोहिणी इत्येव च रूपं तत्र स्त्रियां लभ्यते। अत्र सिद्धान्तप्रतिपादनपूर्वकम् अस्माभिः विचारः कृतः इति। एतावान् विषयः गतपाठे अस्माभिः पठितः। गतपाठस्य अन्ते व्याख्यायाः च पङ्क्तिः इत्थम् आसीत्। आकृतिगणत्वादिति स्त्रीविशिष्टजातार्थवृत्त्योः अनयोः पिप्पल्यादौ निवेशे महाभाष्योदाहरणमेव प्रमाणम्। महाभाष्ये तथा उदाहृतम्, अतः एवं रीत्या प्रतिपाद्यते, एवं रीत्या उदाह्रियते इति। इतः अग्रे अधुना अस्माभिः अत्र वर्तते पठनीयम्। प्रकृते अग्रे वार्तिकं वर्तते। तच्च वार्तिकम् इत्थम्। एवञ्च अधुना 20 पाठस्य, शैशिकप्रकरणस्य 20 पाठस्य आरम्भः अपि जायते। भवतु। अग्रिमं वार्तिकं च इत्थं भवति। लुक् तद्धितलुकि इति। हो, क्षन्तव्यः, तत्तु सूत्रं पठितम् अस्माभिः पूर्वं। वार्तिकम् एवम् अस्ति। फल्गुन्यषाढाभ्यां टानौ वक्तव्यौ इति। फल्गुन्यषाढाभ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति रूपं। टानौ इति प्रथमाविभक्तेः द्विवचनान्तं रूपं भवति। वक्तव्यौ इत्यपि प्रथमाद्विवचनान्तं भवति। कः अर्थः? तत्र अर्थकरणात् पूर्वं व्याख्यात्रा किमपि उक्तं खलु, स्त्रियामित्येव। अस्तु अस्तु, वक्ष्यते, अग्रे वदिष्यति, अग्रे आरभामहे। तर्हि प्रकृते फल्गुनिषाढाभ्यां टानौ वक्तव्यौ इत्यतः पूर्वं मूले उक्तं खलु स्त्रियामित्येव। अस्तु, आदौ सूत्रार्थं पश्यामः। सूत्रार्थः अग्रे उक्तः वर्तते व्याख्यात्रा। पश्यन्तु, नाम व्याख्यायां स्त्रियामित्येव तथा भाष्यादिति भावः इति इतः अग्रे पङ्क्तिं पश्यन्तु। सा पङ्क्तिः सूत्रार्थभूता पङ्क्तिः वर्तते। किम् उक्तवान् पश्यन्तु। फल्गुनी अषाढः इत्याभ्यां, फल्गुनी च अषाढः च, फल्गुन्यषाढे ताभ्यां, फल्गुन्यषाढाभ्याम्, एवं खलु तत्र विग्रहः ज्ञेयः। इत्याभ्यां क्रमात् टः अञ्च, नाम फल्गुनी शब्दात् टः इति प्रत्ययः जातार्थे भवति। अषाढः इति शब्दात् अन् इति प्रत्ययः भवति, एवं खलु। अञ्च स्त्रीत्वविशिष्टजातार्थे, स्त्रीत्वविवक्षायां जातार्थे वक्तव्यौ, नाम एतौ प्रत्ययौ वक्तव्यौ इत्यर्थः इति वार्तिकार्थः। इदानीं मूले पश्यन्तु किम् उक्तं। स्त्रियाम् इत्येव। तद्वस्तुतः वार्तिकस्य अर्थम् उक्त्वा अग्रे व्याख्यातरा कथनीयं, परन्तु सः पूर्वम् उक्तवान् किं, तथा भाष्यादिति भावः, नाम स्त्रियामेव, नाम स्त्रियाम् एतौ प्रत्ययौ जातार्थे विधीयेते, नाम फल्गुन्यां जाता इत्यस्मिन् अर्थे। क्षन्तव्यः, अषाढायां जाता इत्यस्मिन् अर्थे, नाम स्त्रियां भवतः एतौ प्रत्ययौ कुतः, कथमिदमुच्यते इति चेत्, तथा भाष्यात्, नाम भाष्ये तथा उक्तं वर्तते, भाष्यं तत्र प्रमाणं भवति इति। उदाहरणद्वयं प्रदत्तं, फल्गुनी अषाढा इति। तत्र विग्रहः क्रियते व्याख्यात्रा फल्गुन्योः जाता इति। नाम नक्षत्रद्वयस्य तत्र फल्गुनी इति व्यवहारः स्यात् कदाचित्। तत्र ज्योतिषशास्त्रस्य द्रष्टव्यं, तस्य व्यवस्था द्रष्टव्या। अस्तु, फल्गुन्यां जाता इति अन्यत्रापि विग्रहः क्वचित् दृश्यते। भवतु, नाम एवम् अग्रे कथयति। नक्षत्राणोपवादः टः, टप्रत्ययः इति। फल्गुनी इति शब्दात्
तद् सिन्धुवेलात् दृदुनक्षत्रेभ्योऽण् इत्यनेन यः अण् प्रत्ययः विधीयते तम् अणं प्रबाध्य प्रकृते टप् प्रत्ययः प्रवर्तते। अतः तत्र फल्गुनी टा इति लभ्यते। ट इत्यस्य टकारस्य इतसंज्ञा भवति, अकारः अवशिष्यते। फल्गुनी यस्येति चेति इकारलोपः, यस्येति चैत्यनेन इकारस्य लोपः भवति। फल्गुन् फल्गुन इति मूलशब्दः सिद्धः भवति। ततः अग्रे कथयति जातार्थस्त्रीत्वे, जाता इति खलु साधनीयम्। अतः टित्वात् ङि, टित् अस्ति एषः फल्गुनशब्दः अकारान्तः यः लब्धः सः टित् अस्ति। अतः टिड्ढाण इत्यनेन ङि प्रत्ययो भवति जातार्थस्त्रीत्वविवक्षिते। अतः फल्गुन फल्गुन इ भत्वात् नकारोत्तरवर्तिनः अकारस्य लोपः, फल्गुन् इ फल्गुनि फल्गुनी इति रूपं सिद्धं भवति। अणं प्रबाध्य टप् प्रत्ययः प्रवृत्तः। अतः आदिवृद्धिः न जाता तावदेव, अन्यथा फाल्गुनी इति भवति स्म यदि अण एव विधीयते स्म। अग्रे अषाढः, तत्र विग्रहः उच्यते अषाढासु जातः इति, अथवा अषाढायां जातः इति वा इति विग्रहे कथयति नक्षत्राणोपवादः अन् इति। एवं किल। तत्र नक्षत्रान् केन प्राप्तः, तद् सिन्धुवेलात् दृदुनक्षत्रेभ्यो तस्य अन् यस्येति च इत्यनेन तत्र अषाढः इत्यत्र विद्यमानस्य ढकारोत्तरवर्तिनः आकारस्य लोपः भवति। अषाढ अनः अवशिष्यते, नित् अस्ति सः प्रत्ययः। कथयति यस्येति इति आकारलोपः। आषाढ पुनः अषाढ इत्येव खलु लब्धः, न अषाढ इति अकारान्तः शब्दः खलु लब्धः। ततः कथयति जातार्थे स्त्रीत्वे टाप्, प्रकृते जातार्थे स्त्रीत्वे तत्र टाप् प्रत्ययः वक्तव्यः। अषाढ पुनः भत्वात् अलोपः, अषाढ अषाढा सुप्रत्ययः हल्ङ्यादिना तस्य लोपः, अषाढा इति रूपं सिद्धं भवति। तत्र कथयति शविष्ठा फल्गुन्य अग्रे व्याख्याता कथयति शविष्ठा फल्गुनी इत्यादिना टानोर्लुक्तुना। एवं खलु शविष्ठा फल्गुन्यनुराधः स्वातिष्य पुनर्वसु हस्तविशाखाषाढः बहुलाल्लुकु इति। एवं खलु तत्र फल्गुनी इति शब्दोऽपि वर्तते, अषाढः अषाढ इत्यपि शब्दो वर्तते। अतः तेन टप् प्रत्ययस्य अथवा अपि च अन् प्रत्ययस्य यः च शविष्ठा यश्च फल्गुन्यषाढाभ्यां टानौ वक्तव्यौ इत्यनेन यः प्रत्ययः उच्यमानः वर्तते, यत् प्रत्ययद्वयम् उच्यमानं वर्तते, तत् प्रत्ययद्वयस्य लुक् स्यात् खलु, परन्तु उच्यते तेन टानोः तु लुक् न, लुक् तु न, कुतः न, तत्र उच्यते विधानसामर्थ्यात्। नाम विधानसामर्थ्यात् लुग् न भवति इति। एवं खलु। यदि लुगेव कर्तव्यः तर्हि विधानमेव कुतः वा न वा। तर्हि तु औत्सर्गिकः यः अण् सः एव, अथवा नक्षत्राण यः सः एव पर्याप्तः खलु, तस्य विधानं लुक् तावदेव। तर्हि प्रकृतेपि टप् प्रत्ययस्य अन् प्रत्ययस्य लुगेव यदि विधेयः तर्हि विधानमेव व्यर्थं स्यात्। अतः विधानसामर्थ्यात् एव टानोः शविष्ठा फल्गुन्यषाढः शविष्ठा फल्गुन्यनुराधः स्वातितिष्य पुनर्वसु हस्तविशाखाषाढः लुक् विशाखाषाढः बहुलाल्लुक् इत्यनेन सूत्रेण लोपो न भवति इति सैद्धान्तिकः कश्चन विशिष्टः विचारः अत्र कृतः। सम्यक्। एतावान् विशेषः अस्मिन् वार्तिके भवति। अग्रे पश्यामः किं कथयति।
अग्रे वार्तिकान्तरं वर्तते, वार्तिकञ्च इत्थं वर्तते। किमस्ति पश्यन्तु, शविष्ठाषाढाभ्यां छण् वक्तव्यः इति। तत्र सूत्र वार्तिकस्य अर्थः आदौ पदच्छेदः शविष्ठाषाढाभ्याम् इति। तत्र शविष्ठा अपि च अषाढा इति। शविष्ठा तत् सूत्रे प्रथमतया एव वर्तते, नाम शविष्ठा फल्गुन्युनुराधः इत्यत्र। अपि च अषाढाभ्यां छण् वक्तव्यः। कः अर्थः, कः अस्य अर्थः इति चेत् स्त्रीलिङ्गवाच्ये सति, नाम स्त्रियां तत्र स्त्रीत्वविवक्षिते सति, स्त्रीत्वे विवक्षिते सति नैव, तथा न, स्त्रीत्वं विवक्षितं भवतु वा न वा भवतु इति। शविष्ठा अपि च अषाढः इति आभ्यां शब्दाभ्यां छण् इति प्रत्ययः भवति। अत एव तत्र मूले वक्ष्यते किम्, अस्त्रियामपि, अविशेषेण इदमुच्यते। नाम अयं विशेषेण पुल्लिङ्गाय एव एषा व्यवस्था इति नास्ति, अथवा नपुंसक अथवा स्त्रीलिङ्गाय एव एषा व्यवस्था इति नास्ति। स्त्रीलिङ्गं वा भवतु पुल्लिङ्गं वा भवतु, तत्र आभ्यां शब्दाभ्यां छणेव वक्तव्यः। एवं खलु। छणः णकारः यः तस्य इति संज्ञा भवति, छकारः इति अवशिष्यते। तस्य च अग्रे ई आदेशः उदाहरणे वक्ष्यते। व्याख्याता किं कथयति तत् पश्यामः। अत्र स्त्रियाम् इति न सम्बध्यते। भाष्ये तथोदाहरणादिति भावः इति। भाष्ये शाविष्ठीयः इत्यादीनि उदाहरणानि उपस्थापितानि अथवा दृश्यन्ते। शाविष्ठीयः, आषाढीयः इति तत्र पुल्लिङ्गे उदाहरणं दृश्यते। अतः स्त्रियाम् इत्यस्य सम्बन्धः अत्र नास्ति। नाम विशेषेण स्त्रियाम् इति सम्बन्धः नास्ति। स्त्रियामपि भवितुमर्हति, पुंसि अपि भवितुमर्हति इति। अग्रे उदाहरति किं, शाविष्ठीय इति व्याख्याता कथयति। शाविष्ठीयः इति तत्र विग्रहं प्रदर्शयति। शविष्ठासु जातः इत्यर्थः। तदेव तत्र श्रवणनक्षत्रस्य नामान्तरं भवति किं, शविष्ठा। समीचीनं। तर्हि तत्र शविष्ठा इति शब्दात् अथवा शविष्ठा इति सुबन्तात् अथवा सुप्रत्ययान्तात् जातः इत्यस्मिन् अर्थे, नाम तत्र जातः इत्यस्मिन् अर्थे सन्धिवेलाद् ऋतुनक्षत्रेभ्योऽण् इत्यस्मात् सूत्रात् अण् इति प्राप्तः भवति। परन्तु तमणं प्रबाध्य प्रकृते शविष्ठाषाढाभ्यां छण् वक्तव्यः इत्यनेन वार्तिकेन छण् इति प्रत्ययः भवति तत्र जातः इत्यस्मिन् अर्थे। तदेव व्याख्याता कथयति छण् ईयः अर्थात् आयनीयः फडखजगां प्रत्ययादीनां तेन सूत्रेण छकारस्य स्थाने ईय इति आदेशो भवति। णकारस्तु इति संज्ञत्वात् लुप्यते, छकारोत्तरवर्ती अकारस्तु तथैव तिष्ठति। एवं खलु। शविष्ठा ईय, यस्येति चैत्याकारलोपः, तेन आकारस्य लोपः। शविष्ठ ईय, शविष्ठीय नैव। अग्रे किं कथयति, सत्यम्। अत्र आदिवृद्धिः निमित्तम् अस्ति णकारः, णित्वात् आदिवृद्धिः। श इत्यत्र रेफोत्तरवर्ती यः अकारः सः वृद्धिं प्राप्नोति। अतः शाविष्ठीय इति तत्र भवति सिद्धं रूपम्। समीचीनम्। ततः अपरं रूपम् अत्र उक्तम् आषाढीयः इति। तस्य विग्रहः कथम्, अषाढासु जातः इति। तस्यापि रूपसिद्धिः यथा प्राक्तनस्य कृता तद्वद् अत्रापि नक्षत्रान् प्राप्तः भवति सिन्धुवेलाद् ऋतुनक्षत्रेभ्योऽण् इत्यस्मात्। तमणं प्रबाध्य
तत्र शविष्ठाषाढाभ्यां क्षण वक्तव्यः इत्यनेन सूत्रेण क्षण इति प्रत्ययः भवति, तस्य छ इति अवशिष्यते। एवं खलु। ईयादेशः अषाढ ईय, यस्येति चैत्यनेन नैव अषाढा ईय, यस्येति चैत्यनेन आकारलोपः अषाढ ईय आदिवृद्धिः केन तद्धितेषु चामादेः इत्यनेन आषाढ ईय आषाढीय इति रूपं तत्र सिद्धं भवति। अषाढः सुजातः इति अर्थः तस्य भवति इति। जाता इति अर्थः चेत् तर्हि तु स्त्रीत्वविवक्षायां टाप् प्रत्ययः भवति इति। समीचीनम्। अतः इदं रूपद्वयम् अत्र यदुक्तं तत्र भवति कश्चन अयं विशेषः। सम्यक्। अपि च प्रकृतेपि तद्वदेव, नाम यथा अस्माभिः गतसूत्रे विचारितं तद्वदेव अत्रापि विचारणीयम्। नाम प्रकृतिशविष्ठा फल्गुन्यनुराधः इत्यादिना सूत्रेण, यथा तस्मिन् सूत्रे शविष्ठा इति शब्दो पठितः, अषाढः इत्यपि शब्दः पठितः, एवं खलु। तर्हि ताभ्यां प्रकृते विहितस्य क्षणः लुक् न भवति इति। वा न वा? तर्हि पूर्वम् अस्माभिः किम् उदाहरणं किं दत्तं? शविष्ठा इति शब्दः पठितः एव खलु। तर्हि तत्र साधितं किम्? शविष्ठासु जातः श्रविष्ठः, एवं खलु। तर्हि सा शविष्ठासु जातः श्रविष्ठः इत्यपि खलु साधितं, तत्र नक्षत्राणः लुक्, एवं किल। तर्हि पुल्लिङ्गे तर्हि द्विविधं रूपं तत्र लब्धं भवति। शविष्ठः इत्यपि वर्तते, शाविष्ठीयः इत्यपि वर्तते। अपि च पूर्वम् अषाढः सुजातः अषाढः इत्यपि रूपं भवति, अषाढीयः इत्यपि रूपं भवति, एवं खलु। तर्हि अयं क्षण यः विहितः वर्तते तस्य विधानसामर्थ्यात् प्रकृते लुक् न भवति, नाम शविष्ठाषाढा फल्गुनिराधा इत्यनेन लुक् न भवति। नाम नक्षत्राण यः वर्तते तस्य तु लुक् भवति, नक्षत्राण यः वर्तते तस्य तु लुक् भवति, एवं किल। अपि च अस्त्रियामपि इत्युक्तं, स्त्रियामपि रूपम् अपेक्षितं खलु। स्त्रियाम् अपि शाविष्ठीया अषाढीया इत्यादीनि रूपाणि अपेक्षितानि, तदर्थमपि अस्य प्रयोजनं वर्तते। पुल्लिङ्गे तु तर्हि द्विविधं रूपं सिद्धम् इति अपि तत्र अस्माभिः बुद्धिः कर्तव्या, एवं किल। शविष्ठः अषाढः इत्यपि, शाविष्ठीयः आषाढीयः इत्यपि रूपद्वयं तत्र अवगन्तव्यम्। सम्यक्। ततः अग्रे उच्यते सूत्रं, नाम एतद्वार्तिकगतः एतावानेव विशेषः आसीत्। अग्रे सूत्रं वर्तते जे प्रोष्ठपदानाम् इति। जे इति सप्तम्यन्तं भवति तत्र पदं, प्रोष्ठपदानाम् इति षष्ठीविभक्तेः बहुवचनं भवति, एवं किल। तत्र तद्धितप्रकरणसम्बद्धम् इदं सूत्रं, न तु तद्धितप्रकरणस्थम् इदं सूत्रम् इत्यपि अवधानं कर्तव्यं। तत्र जे प्रोष्ठपदानाम् इत्यत्र जे इति अस्ति खलु, तेन विशिष्टः कश्चन अर्थः विवक्षितः वर्तते, तद् अग्रे वक्ष्यते।
प्रकृते किं किम् अनुवर्तते तदादौ पश्यामः। तद्धितेष्वचामादेः इति सूत्रम् अनुवर्तते, यतः सप्तमाध्यायस्य तृतीयपादस्य अयं प्रसङ्गः वर्तते। तत्रापि 18 सूत्रं भवति। सम्यक्। मृजेर्वृद्धिः इत्यतः वृद्धिः इत्यनुवर्तते। ञणिति इत्यस्मात् ञणिति इति समग्रं सूत्रमपि अनुवर्तते। किति च इत्यस्मात् सूत्रात् किति इति अनुवर्तते। उत्तरपदस्य इत्यस्मिन् अधिकारे इदं सूत्रं भवति। नाम उत्तरपदवृद्धिविधायकम् इदं सूत्रम् अस्माभिः अधुना अत्र पठ्यमानं वर्तते इत्यर्थः। सम्यक्। तत्र व्याख्याता कथयति। नैव आदौ सूत्रार्थः खलु कर्तव्यः। मूले सूत्रार्थः उक्तः अस्ति। अस्तु, तत् सूत्रार्थं प्रति प्रापयिष्यति। ततः पूर्वं व्याख्याता किं कथयन् अस्ति तत् पश्यामः। आदिवृद्धिप्रकरणे उत्तरपदस्य इत्यधिकारे इदं सूत्रं ज्ञातं। तदाह किमाह प्रोष्ठपदानाम् इति। मूले पश्यन्तु। प्रोष्ठपदानाम् उत्तरपदस्य अचाम् आदेः वृद्धिः स्यात् जातार्थे ङिति णिति किति च। जातार्थे ङित् प्रत्ययः णित् प्रत्ययः अथवा कित् प्रत्ययो वा विहितः भवति तादृशप्रत्यये परतः। एवं खलु। अग्रे कथयति जशब्देन जातार्थप्रत्ययो विवक्षितः इति। जे ज इति शब्दस्य सप्तमी विभक्तेः एकवचनं भवति खलु जे इति। किं तेन विवक्षितम् इति चेत् तेन प्रकृते जातार्थः, नाम तत्र जातः इत्यत्र यः जातार्थः उक्तः सः अत्र जशब्देन विवक्षितः वर्तते। अस्तु, लाघवेन सूत्रकारेण उक्तमस्ति तावदेव। अन्यथा जाते प्रोष्ठपदानाम् इत्यपि वक्तुं शक्नोति स्म। लाघवेन उक्तं वर्तते। समीचीनं। जातार्थ इति तदाह जाता मूले उक्तं खलु जातार्थे इति। जातार्थे इति अर्थः तस्मादागतः इति। समीचीनं। तर्हि प्रोष्ठपदाः एते के इति चेत् तत्तु उदाहरणेषु भविष्यति स्पष्टता। तत्र कथयति प्रोष्ठपदानाम् इति बहुवचनस्य प्रयोजनमाह बहुवचने इति। कुत्र उक्तं? मूले उक्तम्। आम्, अस्तु। तत्पश्चात् आदौ उदाहरणानि पश्यामः। तत्र प्रोष्ठपदासु जातः प्रोष्ठपादो माणवकः इति। तत्र प्रोष्ठपदासु जातः इति विग्रहः उच्यते। तत्र प्रोष्ठपदा इत्यस्य कः अर्थः भवति? तत्र पूर्वभाद्रपदा अथवा उत्तरभाद्रपदा इत्यनयोः नाम तत्र प्रोष्ठपदा इति भवति। गणितशास्त्रस्य ऐतिह्यम् अत्र द्रष्टव्यम्, अथवा गणितशास्त्रीया व्यवस्था अत्र द्रष्टव्या। सम्यक्। तर्हि प्रोष्ठपदा इति सुबन्तात् नाम सप्तम्यन्तात् तत्र सिन्धुवेलादृतनक्षत्रेभ्यो इत्यनेन सूत्रेण तत्र अणप्रत्ययः विधीयते। तत्र जातः इत्यस्मिन् अर्थे प्रोष्ठपदा अ। इदानीं तद्धितेष्वचामादेः इत्यनेन सूत्रेण आदिवृद्धिः प्राप्ता भवति, परन्तु सा नापेक्षिता। अत्र प्रोष्ठपदा इत्यत्र पूर्वपदं किम् अस्ति? प्रोष्ठ। उत्तरपदं किं वर्तते? पदा। एवं खलु। आदिवृद्धिः प्राप्ता, परन्तु जे प्रोष्ठपदानाम् इत्यनेन सूत्रेण उत्तरपदादिवृद्धिः क्रियते। उत्तरपदं किं? पदा। तस्य आद्यः अचकः पकारोत्तरवर्ती अकारः, तस्य स्थाने आकारः विधीयते। अतः प्रोष्ठपादा इति सिद्ध्यति। प्रोष्ठपादा अण् इत्यवस्थायां यस्येति च इत्यनेन आकारलोपः भवति। प्रोष्ठपाद् अ। प्रोष्ठपाद सुप्रत्ययः सस्य रुत्वविसर्गे सति तत्र प्रोष्ठपादः इति रूपं सिद्धं भवति। सम्यक्।
ततः प्रत्युदाह्रियते। मूले पश्यन्तु किमुक्तं, जे इति किं प्रोष्ठपदासु भवः प्रौष्ठपदः इति। एवं खलु। नाम जातार्थे एव एषा व्यवस्था, तत्र भवः इत्यस्मिन् अर्थे तु एषा व्यवस्था न। तत्र तु तत्र भवः इत्यस्मिन् अर्थे अणि सति उत्तरपदादिवृद्धिः इति न, परन्तु पूर्वपदादिवृद्धिरेव भवति। अतः तत्र तु रेफोत्तरवर्ती यः ओकारः प्रोष्ठपदा इत्यत्र तस्य औकारः भवति। प्रौष्ठपदा अण, प्रौष्ठपद् अ, प्रौष्ठपद। ततः सुप्रत्ययः सस्य रुत्वे विसर्गे सति प्रौष्ठपदः इति रूपं तत्र भवति सिद्धं। सम्यक्। इदानीं तत्र कथयति व्याख्याता, प्रोष्ठपदानाम् इति बहुवचनस्य प्रयोजनमाह। नाम प्रोष्ठपदानाम् इति बहुवचनं कुतः कथयति, बहुवचननिर्देशात् पर्यायोऽपि गृह्यते। एवं खलु। नाम उक्तं खलु, नाम भद्रपदा, पूर्वभद्रपदा, उत्तरभद्रपदा, पूर्वभद्रपदा अथवा भद्रपदा इत्यस्य नामान्तरं भवति खलु प्रोष्ठपदा इति। एवं किल। तर्हि बहुवचनग्रहणसामर्थ्यात् प्रोष्ठपदा इत्यस्य शब्दस्य पर्यायशब्दोऽपि अत्र गृह्यते। अतः तत्र उदाह्रियते भद्रपादः इति। एवं खलु। तत्र भद्रपदासु जातः इति विग्रहः उच्यते। एवं खलु। तर्हि भद्रपदासु भद्रपदा इति सप्तम्यन्तात् तत्र अणप्रत्ययः सिन्धुवेला धृतनक्षत्रेभ्योऽण्। एवं खलु। अन्या सर्वापि प्रक्रिया पूर्ववत्। आदिवृद्धिः प्राप्ता भवति, परन्तु जयप्रोष्ठपदानाम् इत्यनेन सूत्रेण उत्तरपदादिवृद्धिः भवति। अतः पदा इत्यत्र पकारोत्तरवर्तिनः अकारस्य एव वृद्धिः भवति। भद्रपादा इति अण, भद्रपादा भत्वात् अलोपः यस्येति चैतन्येन भद्रपाद भद्रपाद सुप्रत्ययः सस्य रुत्वे विसर्गे सति भद्रपादः इति रूपं तत्र भवति सिद्धं। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे उत्तरपदवृद्धिविधायके सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पुनः चतुर्थाध्यायं प्रति आगच्छामः। तत्र पूर्वम् इतः पूर्वम् अस्माभिः तत्र शविष्ठा फल्गुन्यनुराधः स्वातितिश पुनर्वसु हस्तविशाखाषाढा बहुला लुग् इति लुग् विधायकं सूत्रं यद् चतुर्थाध्याये पठितं, साक्षात् तस्मात् अग्रिमं सूत्रम् अधुना वयं पठामः। तदपि लुग् विधायकमेव। एवं खलु। तच्च सूत्रं भवति एवं। कथं? स्थानान्तगोशालखरशालाच्च इति। तत्र पदच्छेदः द्रष्टव्यः। स्थानान्तगोशालखरशालात् इति पञ्चमी विभक्तेः एकवचनं भवति। च इति अव्ययपदं भवति। एवं खलु। तत्र उच्यते एभ्यः, अस्तु आदौ अस्य विग्रहादिकम् अनुवर्तनादिकमपि पश्यामः। स्थानम् अन्ते यस्य सः स्थानान्तः, स्थानान्तः बहुव्रीहि भवति। अपि च स्थानान्तश्च गोशालञ्च। एवं खलु। खरशालञ्च स्थानान्तगोशालखरशालं, तस्मात् स्थानान्तगोशालखरशालात्। एवम् इतरेतर क्षन्तव्यः। समाहारद्वन्द्वः अत्र भवति। च इति तु अव्ययपदम् अस्ति एव। शविष्ठा फल्गुन्यनुराधः इत्यादिसूत्रात् प्रकृते लुक् इति अनुवर्तते। एवं खलु।
तत्र जातः इति सूत्रं लभ्यते। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद् वा शेषे इति अपि सर्वम् अत्र लभ्यते। सम्यक्। इदानीं सूत्रार्थं प्रति आगच्छामः। उच्यते एभ्य इति। एभ्यः केभ्यः? तत्र कथयति व्याख्याता। स्थानान्त नाम स्थानम् अन्ते यस्य तादृशशब्दः स्थानान्त गोशाल खरशाला एतेभ्यः इत्यर्थः। नाम इति एतेभ्यः शब्देभ्यः। तत्र मूले पश्यन्तु। एभ्यः जातार्थप्रत्ययस्य लुक् स्यात्। एभ्योऽपि जातार्थप्रत्ययस्य लुक् भवति इत्यर्थः। सम्यक् उदाह्रियते। गोस्थाने जातः गोस्थानः इति उदाह्रियते खलु मूले। तस्य विग्रहः मूले एव उक्तः। किं गोस्थाने जातः गोस्थानः गोस्थाने जातः इत्यर्थः इति कथयति व्याख्याता। गोः स्थानं गोस्थानं। तस्मिन् गोस्थाने यः जातः सः गोस्थानः। तर्हि प्रकृते गोस्थान इत्यस्मात् शब्दात् तत्र जातः इत्यनेन सूत्रेण औत्सर्गिकः अण विधीयते। तस्य अणः अनेन लुक्। अतः गोस्थान इति शब्दात् सुप्रत्ययः सस्यऋत्विसर्गे सति गोस्थानः इति रूपं तत्र भवति सिद्धं। सम्यक्। ततः गोशालः इति। तर्हि कथं विग्रहः? गोशाले जातः। व्याख्याता कथयति गोशाले जातः इत्यर्थः। तर्हि तस्मिन् अर्थे अणप्रत्ययः तत्र जातः इत्यनेन तस्य स्थानान्त गोशाल खरशालाच्च इत्यनेन लुक्। गोशाल सुप्रत्ययः सस्यऋत्विसर्गे सति गोशालः इति रूपं सिद्ध्यति। अग्रे कथयति एवं खरशालः। मूले उक्तं खलु खरशालः। खरशाले जातः इति विग्रहः। खरशाले नाम तदेव गोशालः नाम गोशाला इति स्त्रियामपि उच्यते, पुल्लिङ्गे अपि अस्ति गोशालः इति। खरशालः इति एवं खलु। अतः तत्र खरशाले इति शब्दात् सुप्रत्यये नैव खरशाल इति शब्दात् तदेव खरशाल इत्यत्र सप्तम्यन्तात् सुबन्तात् अणि सति पूर्वदेव सर्वमपि कार्यं। लुक् अस्ति तर्हि आदिवृद्ध्यादि प्रसङ्गोऽपि न भवति परतः अणित्वाभावात्। खरशालः इति रूपं सिद्धं भवति। अग्रे कथयति सर्वत्र अणो लुकि नादिवृद्धिः उक्तः एव विषयः। अग्रे आगच्छन्तु। ननु शालाशब्दस्य स्त्रीलिङ्गत्वात् ह्रस्वनिर्देशः अनुपपन्नः। आमामां मध्ये शङ्का जाता आसीत् ममापि। तस्याः परिहारः उच्यमानः अस्ति। शालाशब्दस्तु नित्यस्त्रीलिङ्गः खलु, वा न वा? अतः कथं तत्र गोशाला खरशाला इति उच्यते इत्यत आह विभाषासेनेति। तत्र सूत्रमस्ति खलु विभाषासेनासुराच्छायाशाला निशाना। इदं च सूत्रम् अस्माभिः पूर्वं पठितं खलु। किम् अनेन सूत्रेण उच्यते स्मरन्ति वा? अपि च कस्मिन् प्रकरणे इदं सूत्रं पठितं? समासेषु खलु पठितं क्वचित्। किमुच्यते? सेनासुरा छायाशाला निशा इत्येवम् अन्तः तत्पुरुषः नपुंसकलिङ्गः भवति। विभाषा विकल्पेन भवति। नपुंसकलिङ्गत्वं तेन सूत्रेण विधीयते। एवं खलु। तदेव उक्तं किं नाम विभाषासेना इति नपुंसकत्वे ह्रस्वत्वम् इति, वा न वा? तेन प्रकृते नाम तेन शालान्तस्य तत्पुरुषस्य
नपुंसकलिङ्गत्वं विधीयते केन सूत्रेण विभाषासेना सुराच्छाया शालानिशानाम् इत्यनेन नपुंसकलिङ्गत्वं यदि विहितं तर्हि ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन सूत्रेण तस्य अन्त्यस्य आकारस्य ह्रस्वः भवति। एवं खलु। अतः एव प्रकृते तादृश ह्रस्वत्वस्य निषेधः कृतः निर्देशः कृतः अथवा पठनं कृतं सूत्रे गोशालः खरशालः इति उक्तं। गोशालात् खरशालात् गोशालखरशालात् च इत्युक्तम्। एवं खलु। व्याख्याता कथयति लिङ्गविशिष्टपरिभाषया स्त्रीलिङ्गादपि लुकु इति। स्त्रीलिङ्गादपि प्रकृते लुक् भवति। प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति शब्दाधिकारे यत् पठितं तद्ग्रहणसामर्थ्यात् स्त्रीलिङ्गस्यापि प्रकृते लुक् भवति इति। सम्यक्। अतः तत्र लुकि सति नाम स्त्रीलिङ्गे अपि तस्य प्रत्ययस्य लुक् भवति। कस्य? तत्र जातः इति औत्सर्गिकः यः अण् प्राप्तः भवति तस्य लुक् भवति। अतः स्त्रीलिङ्गे तर्हि गोशाला खरशाला इति अदन्तत्वात् टाप् भविष्यति। गोशाला खरशाला इति स्त्रीलिङ्गे भविष्यति। गोशाला कोऽर्थः? गोशाले जातः जाताया, खरशाले जाताया सा खरशाला। एवं खलु। इति यद्यपि मूले अयं विषयः न उक्तः, व्याख्यात्रा अस्माकं कृते स्मारितः अथवा बोधितः। नाम स्त्रीलिङ्गे अपि प्रकृते रूपाणि भवन्ति इति। एवं खलु। इति एतावान् विशेषः एतत् सूत्रे भवति। इदानीं लुकः विकल्पः अग्रे अस्माभिः पठ्यते। तदर्थं सूत्रम् इत्थं भवति। वत्सशालाभिजिदश्वयुक्च्छतभिषजो वा इति। तत्र पदच्छेदम् आदौ पश्यामः। वत्सशालाभिजिदश्वयुक्च्छतभिषजः इति एकं पदं वर्तते। पञ्चमी विभक्तिः तत्र भवति, एकवचनं च भवति। वा इति अव्ययं भवति। कथं विग्रहः? वत्सशालञ्च। अत्र व्याख्याता तु वत्सशाला इति कथयति। वत्सानां शाला तर्हि वत्सशालम् इति खलु वक्तव्यं। विभाषासेनासुराच्छाया शालानिशानाम् इति विग्रहं पुरस्कृत्य वत्सशालम् इति खलु वक्तव्यं वा न वा? विभाषा नैव विकल्पेन उच्यते। सत्यं सत्यं सत्यम्। अहमेव भ्रान्तः। सम्यगेव कथयति। विभाषा वत्सशाला इति सम्यगेव प्रयुज्यते। कुतः? विभाषासेनासुराच्छाया शालानिशानां विभाषया उच्यते खलु। अतः वत्सशाला इत्यपि वक्तुं शक्यते, क्लेशो नास्ति। तर्हि विग्रहे वत्सशालञ्च अथवा वत्सशाला च इति उक्त्वा अग्रे विग्रहः वक्तव्यः। वत्सशाला च अभिजिच्च अश्वयुक् च शतभिषक् च वत्सशालाभिजिदश्वयुक्च्छतभिषजः वत्सशालाभिजिदश्वयुक्च्छतभिषक् समाहारद्वन्द्वः वर्तते अत्र। तस्मात् वत्सशालाभिजिदश्वयुक्च्छतभिषजः। एवं खलु। ततः अग्रे उक्तमेव वा इति अव्ययं भवति। प्रकृते शविष्ठा फल्गुन्यनुराधः इत्यादि सूत्रात् लुक् इति अनुवर्तते। तत्र जातः इति सूत्रम् अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तथिताः समर्थानां प्रथमाद् वा शेषे एते सर्वेपि अत्र अनुवर्तन्ते, लभ्यन्ते अधिकारवशात्। व्याख्याता कथयति एभ्य इति। नाम मूले उक्तं किं पश्यन्तु। एभ्यः जातार्थस्य लुग् वा स्यात्। तर्हि केभ्यः तत्र व्याख्याता कथयति। वत्सशाला अभिजित् अश्वयुज् शतभिषज्। अश्वयुक् इत्यत्र मूलशब्दः जकारान्तः। अश्वयुज् एवं शतभिषक् इत्यत्र मूलशब्दः जकारान्तः, शतभिषज् इति। एतेभ्यः इत्यर्थः। परस्येति शेषः नाम पञ्चमी श्रूयते अतः।
तस्मादित्युत्तरस्य इति उपतिष्ठते इत्यर्थः। सम्यक्। ततः एकैकशः उदाहरणं प्रदास्यते। तत्र मूले वत्सशाले जातः वत्सशालः इति। तर्हि प्रकृते अपि जातार्थे अण खलु प्राप्तः भवति। केन? तत्र जातः इत्यनेन। वत्सशाल अण प्रकृते नित्यतया लुक् प्राप्यमाणः आसीत्, परन्तु वत्सशालाभिजिदश्वयुक्छतभिषजो वा इत्यनेन सूत्रेण विकल्पेन लुग् भवति। नाम एकस्मिन् पक्षे एव लुग् भवति, अपरत्र तु लुग् न भवति। यत्र लुग् भवति तत्र वत्सशाल इत्येव अवशिष्यते। सुप्रत्ययः सस्य ऋत्वे विसर्गे सति वत्सशालः इति रूपं सिद्धं भवति। सम्यक्। एवमेव वात्सशालः नाम यस्मिन् पक्षे तत्र जातः इत्यनेन विहितस्य अणः लुक् न भवति, तत्र तु सः अण तथैव तिष्ठति, आदिवृद्धिः भवति, अलोपे सति वात्सशाल इत्यस्मात् सुप्रत्यये सति वात्सशालः इति रूपं तत्र भवति सिद्धम्। एवं खलु। ततः अग्रे तत्र उक्तं खलु इत्यादि। नाम इत्यादि इत्यनेन अन्येपि तत्र प्रयोगाः द्रष्टव्याः इति। अभिजितिजातः, तत्र जातः इत्यनेन अण नैव नक्षत्राण अत्र भवति। सिन्धुवेलाद् ऋतुनक्षत्रेभ्यो अण इत्यनेन तत्र जातः इत्यस्मिन् अर्थे अण विधीयते, तस्य लुग् भवति प्रकृतसूत्रेण। केन? वत्सशालाभिजिदश्वयुक्छतभिषजो वा इत्यनेन। एवं खलु। तर्हि अभिजित् इत्येव रूपं भवति। तर्हि अभिजितिजातः अभिजित् इत्येव। यत्र तु अणः लुक् न भवति तत्र तु आदिवृद्धिः भवति। आभिजित् अण, आभिजित् आभिजित सुप्रत्ययः सस्य ऋत्वे विसर्गे सति आभिजितः इति रूपं सिद्धं भवति। एवं खलु। अत्र तदेव नित्यतया नक्षत्राणः लुक् प्राप्यमाणः आसीत्। एवं किल? अभिजित् इति नक्षत्रं नैव। शविष्ठाषाढा फल्गुन्योराधः इत्यत्र अभिजित् इति न पठितं। सत्यं सत्यं। गत उदाहरणेपि मया शविष्ठाषाढः इति नित्यलुक् इति उक्तं खलु। न, तस्य गत उदाहरणेपि प्रवृत्तिः नास्ति, यतः तत्र अयं शब्दः न पठितः। तावदेव। अनेन सूत्रेण साक्षात् विकल्पेन लुग् विधीयते। नाम एकस्मिन् पक्षे लुग् भवति, अपरस्मिन् पक्षे लुग् न भवति इति तावदेव। एवमेव अन्यः शब्दः तृतीयः तत्र वत्सशालः वात्सशालः इति एकं साधितम्। अभिजित् आभिजितः इति द्वितीयं साधितम्। इदानीम् अग्रे पश्यन्तु। अग्रिमः शब्दः वर्तते अश्वयुज् इति शब्दः खलु सूत्रे पठितः। तत्र विग्रहः कथम्? अश्वयुजोः जातः इति विग्रहः कर्तव्यः द्विवचनान्ततया। तत्र अश्वयुज् इत्यस्मात् सप्तम्यन्तात् तत्र जातः इत्यस्मिन् अर्थे अण प्रत्ययः भवति। अश्वयुज् अण, औत्सर्गिकः सः अण। एवं खलु। यथा प्रकृते अश्वयुज् इति नक्षत्रवाचकः न, परन्तु मासवाचकः। तत्र अणि सति तस्य अणः प्रकृतसूत्रेण विकल्पेन लुक्। तर्हि यस्मिन् पक्षे लुक् भवति तस्मिन् पक्षे आश्वयुक् इत्येव भवति। जकारस्य कुत्वादिकं विधाय आश्वयुक् सुप्रत्ययः आयाति, तस्य नैव आश्वयुक् इति न, अश्वयुक् इत्येव भवति। यतः आदिवृद्धिः तु न भवति। अश्वयुक् हल्ङ्यादिनसोर्लोपे सति अश्वयुक् इत्येव विभक्तिकार्यं विधाय अश्वयुक् इति रूपं सिद्धं भवति, स्वादिकार्यं विधाय। यत्र तु जातार्थस्य अणः लुक् न भवति तत्र तु आश्वयुजः इति भवति। अश्वयुज अण, आदिवृद्धिः आश्वयुज आश्वयुज सुप्रत्ययः सस्य ऋत्वे विसर्गे सति आश्वयुजः इति रूपं तत्र भवति सिद्धं। सम्यक्। ततः
तत्र अग्रे उच्यते। उदाहरणानि सम्पन्नानि। तत्र व्याख्यात्रा किमुच्यते? इत्यादि इति अभिजितिजातः आभिजितः अभिजित् अश्वयुजो जातः आश्वयुजः अश्वयुक् इति। एवं खलु। शतभिषजि जातः, आम्, एतद्द्वयं तु दृष्टम् अस्माभिः। इदानीं तृतीयः शब्दः वर्तते खलु तत्र शतभिषज्। एवं खलु। तत्र शतभिषजि जातः इति विग्रहः उच्यते। तत्र शतभिषा नक्षत्रविशेषस्य नाम शतभिषज् इति। अतः शतभिषज् इति सप्तम्यन्तात् तत्र प्रत्ययः यः वक्तव्यः सः कश्चन विशिष्टार्थे वक्तव्यः वर्तते। तदर्थम् अत्र अग्रे वार्तिकस्य आरम्भः कर्तव्यः वर्तते। एकक्षणम्। व्याख्यात्रा कथयति शतभिषजि जातः शातभिषजः शतभिषक् इति। नाम अत्रापि शतभिषज् इति शब्दात् प्रत्ययः विधीयते, तस्य विकल्पेन लुक् भवति। यस्मिन् पक्षे लुक् भवति तस्मिन् पक्षे तु शतभिषज् शतभिषक् इत्येव रूपं भवति। यस्मिन् पक्षे अणः लुक् न भवति तत्र तु शातभिषजः इति रूपं लभ्यते एव। एवं खलु। परन्तु एतद् प्रयोगविषये नाम शतभिषज् शब्दविषये तत्र विशिष्टा काचित् व्यवस्था अग्रे उच्यमाना वर्तते। तत्र कथयति पश्यन्तु। जातार्थे प्रतिप्रसूतोऽण्वा डिद्वक्तव्यः इति वार्तिकम् अग्रे वर्तते। तत्र विशिष्टः कश्चन अर्थः अस्य वार्तिकस्य अत्र अस्माभिः ज्ञेयः वर्तते। आदौ वार्तिकस्य पदच्छेदं पश्यामः। जातार्थे सप्तमी विभक्तेः एकवचनं भवति। प्रतिप्रसूतः इति प्रथमान्तं भवति। अण इत्यपि प्रथमान्तं भवति। अण इत्यस्य विशेषणं भवति प्रतिप्रसूतः। वा इति अव्ययं भवति। डित् इति प्रथमान्तं भवति। वक्तव्यः इत्यपि प्रथमान्तं भवति। तत्र उच्यते तत्र यद्यपि रूपत्रयम् आहत्य साधनीयं वर्तते। शतभिषजः शातभिषः शतभिषक्। तत्र शातभिषजः शतभिषक् इति रूपद्वयं तु अस्माभिः दृष्टं। शातभिषः इत्यस्मिन् विषये अस्य वार्तिकस्य सम्बन्धः वर्तते विशेषेण। तद्द्रष्टव्यम्। आदौ वार्तिकस्य अर्थः ज्ञेयः भविष्यति। तत्र जातार्थे प्रतिप्रसूतः यः अण् भवति। प्रतिप्रसूतः नाम कः इत्यपि ज्ञास्यते सद्य एव। प्रतिप्रसूतः यः अण् भवति तस्य विकल्पेन डिद्वद्भावः भवति। नाम डिद्वद्भावः अतिदिश्यते तस्मिन्। टेः लोपः यथा स्यात्। तत्र शतभिषज् इत्यत्र अज् इति यः टिभागः वर्तते तस्य यथा लोपः स्यात् तदर्थं तस्य अणः डित्वम् उच्यते, परन्तु विकल्पेन। इदं डित्वमपि विकल्पेन एव उच्यते। सम्यक्। तर्हि तत्र व्याख्याता किं कथयति तत् पश्यामः। कालाट्ठञ् इति ठञा निवर्तितः नाम प्रतिप्रसूतः कथम् इत्यस्य अर्थः उच्यते। नाम कालाट्ठञ् इति ठञा निवर्तितः। औत्सर्गिकः अण्
सन्धिवेलाद् ऋतुनक्षत्रेभ्योऽण् इति सूत्रेण पुनः उत्थितः डिद्वा वक्तव्यः इत्यर्थः। वस्तुतः कालवाचकः खलु अयं शब्दः शतभिषज् इति। वा न वा? नक्षत्रवाचकः कश्चन कालविशिष्टः कालविशेषवाचकः एव खलु शब्दः। तर्हि कालाठञ् इत्यनेन ठञ् प्राप्तः भवति खलु शतभिषज् इति शब्दात्। एवं खलु। इति ठया निवर्तितः औत्सर्गिकः अण् नाम नाम औत्सर्गिकः यः अण् पूर्वं तत्र काल एतद् नाम नाम कालाठञ् इत्यनेन औत्सर्गिकः अण् वार्यते, यतः तत्र जातः इति अर्थः इत्यस्मिन् अर्थे आदौ नाम शतभिषजि जातः इत्यस्मिन् अर्थे औत्सर्गिकः अण् प्राप्तः भवति। एवं खलु। तत्र जातः एवं खलु। तस्य निवृत्तिः कालाठञ् इत्यनेन नाम तस्य बाधः कालाठञ् इत्यनेन क्रियते। कुतः कालवाचकाठञ् भवति इति तेन उच्यते। पुनः सन्धिवेलादृतु नक्षत्रेभ्योऽण् इति सूत्रेण कथयति व्याख्याता। सन्धिवेलादिसूत्रेण पुनः उत्थितः नैव सन्धिवेलादृतु नक्षत्रेभ्योऽण् वाचकशब्दात् तत्र अण् इत्येव प्रत्ययः भवतु। यथा शतभिषा इति नक्षत्रवाचकः खलु शतभिषज् इति शब्दः, अथ अणेव भवतु। नाम पूर्वं कालाठञ् इत्यनेन बाधः कृतः, परन्तु प्रकृतसूत्रेण सः पुनः प्रतिप्रसूयते, नाम पुनः सः लभ्यते, पुनः तस्य प्रतिप्रसवः जायते। एवं खलु। केनचित् क्वचित् कश्चन बाधितः पुनः कस्यचित् सामर्थ्यात् पुनः यः उत्पन्नः भवति सः प्रतिप्रसूतः इति भवति, तस्य प्रतिप्रसवः जातः भवति इति अर्थः। एवं खलु। अतः प्रकृते अपि नाम तादृशः यः प्रतिप्रसूतः अण्, एवं खलु, सः विकल्पेन तदेव कथयति। सन्धिवेलादिसूत्रेण पुनरुत्थितः डित् वा वक्तव्यः, नाम विकल्पेन डित् वक्तव्यः इत्यर्थः। कथयति दृष्टं सामिति सूत्रभाष्ये इदं वार्तिकं पठितं, तत्र इदं वार्तिकं पठितं वर्तते। तर्हि तृतीयमपि रूपं लभ्यते। किं? शातभिष इति कथयति। अणि डित्वपक्षे टिलोपः। तर्हि तद् शतभिषजि जातः इत्यस्मिन् अर्थे वस्तुतः कालाठञ् इत्यनेन ठञ् प्रत्ययः आदौ प्राप्तः, परन्तु नाम आदौ औत्सर्गिकः अण् प्राप्तः, तत्र जातः, परन्तु कालाठञ् इत्यनेन तस्य अणः बाधः कृतः। पुनः ठञ् न भवतु अण् एव भवतु इति तस्य ठञोपि बाधः तत्र सन्धिवेलादृतनक्षत्रेभ्योऽण् इत्यनेन कृतः। अतः अण् अत्र प्रतिप्रसूतः लब्धः। तादृशः अयं प्रतिप्रसूतः अण् विकल्पेन डिद् भवति। यस्मिन् पक्षे डिद् भवति तत्र शतभिषज् अण् इत्यवस्थायां शतभिषज् इत्यत्र अज् इति यः टिभागः तस्य लोपः भवति। शतभिष अणित्वात् आदिवृद्धिः अपि भवति। शातभिष शातभिष सुप्रत्ययः सत्स्य रुत्वे विसर्गे सति शातभिषः शातभिषः इति रूपं तत्र भवति सिद्धम्। सम्यक्। अन्यद्रूपद्वयं यद् वर्तते, एकं रूपं शातभिषजः, तदेव शतभिषज् अण् इति, तदेव अण् यः अण् तु प्रकृते तदेव सिन्धुवेलादृतनक्षत्रेभ्योऽण् इत्यनेन एव वा न वा? तस्य अणः यस्मिन् पक्षे डित्वं नास्ति तत्र वत्सशालाभिजिदश्वयुक् छतभिषजो वा इत्यनेन सूत्रेण विकल्पेन लुक्। तर्हि यस्मिन् पक्षे लुक् न भवति अस्य अणः तत्र शातभिषजः इति रूपं। सम्यक्। यत्र तु अयम् अण् डित् भवति, मूले पश्यन्तु, यत्र तु अयम् अण् डित् भवति तत्र टेः इत्यनेन टेः लोपात् आदिवृद्ध्यादिकं विधाय शातभिषः इति रूपं भवति। सम्यक्। ततः च यत्र अस्य अणः डित्वमपि न भवति, लुगपि भवति। केन?
सूत्रं यत् पठ्यमानम् अस्ति वत्सशालाभिषजो युक्षतभिषजो वा तस्मिन् पक्षे तत्र शतभिषक् इत्येव रूपं भवति। अतः शतभिषजि जातः शातभिषजः अपि भवति, शातभिषोऽपि भवति, शतभिषक् इत्यपि भवति। सम्यक् इति एतावान् विशेषः एतत् सूत्रगतः भवति। इतः परम् अग्रिमं सूत्रम् अग्रिमे पाठे पठिष्यामः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु शैक्षिकप्रकरणस्यास्य 20 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।